ఓం నమో భగవత్యై పద్మనాభప్రియాయై నమో నమః. శుభోదయం. ఆనందాన్ని కలిగించేటువంటి శ్రీ శోభకృన్నామ సంవత్సరం, ఉత్తరాయణం, హేమంత ఋతు, పుష్యమాసంలో కృష్ణపక్షంలో విదియా తిథితో కూడినటువంటి చక్కని స్థిరవాసరం శనివారం నాడు, అదిగో అద్భుతమైనటువంటి మంత్రసిద్ధి క్షేత్రంగా సుప్రసిద్ధమైనటువంటి తిరుచ్చుకనూరు కళ్యాణ క్షేత్రంలో అద్భుతమైన తిరు కళ్యాణ మండపంలో అమ్మవారు అదిగో కళ్యాణం స్వీకరిస్తున్నారు. గోవింద. పవిత్రేణ పునాహిమాన్ శుక్రేణ దేవదీద్యత్ అగ్నే క్రత్వా క్రతో గుమ్రను యత్తే పవిత్రమర్చిషే అగ్నే వితతమంతరాం బ్రహ్మతేన పునీమహే ఉభాభ్యాం దేవ సవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునతి దేవ్యాగాత్ యస్యై భక్వే స్తనవో వీతపృష్ఠాః తయా మదంతః స్వధమాద్యేషు వయజ్ఞస్యామపతయోరయేణాం వైశ్వానరో రశ్మిభిర్మా పునాతు వాతః ప్రాణేనే శిరోమయో భూః యా వా పృథివీ పయసా పయోభిః ఋతావరీ యజ్ఞియేమా పునీతాం బృహద్భిः సవితస్త్రిభిः పరిశిష్టైర్దేవమన్మభిः అగ్నే దక్షైః పునాహిమాన్ येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संहृतगं रसम् सर्वगं सपूतमश्नाति स्वदितं मातरिष्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगं रसम् तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकम् पावमाने स्वस्त्ययनेः सुदुघाहि पयस्वतेः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामां समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातु सोमस्वस्त्या वरुणः समेक्ष्या यमो राजा प्रवृणाभिः पुनातु मा
जातवेदामोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छय्योरावृणीमहे गातुर्यज्ञाय गातुर्यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नोऽस्तु द्विपदे षट्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। चक्रमामयम् अग्निर्मातस्मादेन सो विश्वाः पञ्चद्वग्रः सह यदिवा यदि नक्तमेनाग्नसि चक्रमामयम् वायुर्मातस्मादेन सो विश्वाः पञ्चद्वग्रः सह यदि जाग्रत्यदि स्वप्नयेनाग्नसि चक्रमामयम् सूर्यो तस्मादेन सो विश्वाहन्मुञ्चत्वग्रः सः यद्ग्रामे यदरण्ये यत्सभायां यदिन्द्रिये यच्छोद्ये यदर्ये यदेन स्वग्रमाभयम् यदेकस्यादिधर्माणि तस्याभयज नमसे यदापो अग्न्या इति वरुणे दिशपामहे ततो वरुणनो मुञ्चा अवभृथन चुम्बुणन चेरुरासिन चुम्बुणा अवदेवैर्देवकृतमेनो यक्ष्यवमर्त्यैर्मर्त्याकृतं पुरुरावणो देवर्षस्पाहे समुद्रे ते हृदयमप्स्वन्तः सन्त्वादि सन्तोषधि हृतापाः सुमेत्रिया न आप ओषधयः सन्तु दुर्मित्रिया तस्मै सन्तो योऽस्मान् प्रेष्ठयञ्च वयं विष्मः द्रुपदादेव मुमुचानस्मिन्नस्नातो मलादिवा पूतं पवित्रेणेवाज्यमापशुन्ध्वं त्वमेन सह उद्भयन्तमासस्परिश्रः पश्यन्त उत्तारम् एवं देवत्रासौर्यमगन्मज्योतिरुत्तमम् अपो अद्यान्वाचारिषग्गारसेन समसृक्ष्महे पयस्वानग्नागमन्दं मासग्रस्रजवर्चसा प्रजया च धनेन च यद्धो अस्य दिशे महे समिदासितेजो मयि धेहे समावावर्य पृथिवे समुषा समसूर्याः समविश्वमिदं जगत् वैश्वानरज्योतिर्भूयासं विभून् कामान् यष्णवे भो स्वाहा अभ्यादधामि समिधमग्ने व्रतपते त्वये व्रतं च श्रद्धां चोपे मे धेत्वा दीक्षितो अहम् यत्र ब्रह्म च क्षत्रं च सम्यं चौचरतः स्वः तं लोकं पुण्यं प्रज्ञेशं यत्र देवाः स अग्निना
यत्रेन्द्रश्च वायुश्च सम्यञ्चौचरतः सः तल्लोकं पुण्यं प्रज्ञेशं यत्र सेदर्म विद्यते अग्नेषु नाथ अग्नेषु पृच्छतां परोषपरोः गन्धस्ते सोमामवतो मदायरसो अच्योतः सिञ्चन्ति परे सिञ्चन्त्युत्सञ्चन्ति पुनन्ति च सुराये बभ्रुवै मदे किं त्वा वदति किं त्वः दानावन्तं करं विनामपोपवन्तमुग्धिनम् इन्द्रप्रातर्जोषस्वनः बृहदिन्द्राय गायतमरोतो वृत्रहन्तमम् देवं देवाय जागृवे केन ज्योतिरजनयं वृतावृतो देवं देवाय जागृवे सिञ्चन्ति परे सञ्चन्त्युत्सञ्चन्ति पुनन्ति च सुराये बभ्रुवै मदे किं त्वा वदति किं त्वः दानावन्तं करं विनामपोपवन्तमुग्धिनम् इन्द्रप्रातर्जोषस्वनः बृहदिन्द्राय गायतमरोतो वृत्रहन्तमम् केन ज्योतिरजनयं वृतावृतो देवं देवाय जागृवे अध्वर्यो अद्रेभ्यः सुतग् सोमं पवित्र आनय पुनेहेन्द्राय पातवे यो भूतानामधिपतिर्यस्मिन् लोका अधिश्रुताः य ईशे महतो महाग्रस्तेन गृह्णामि त्वामहं मये गृह्णामि त्वामहम् उभयमगृहेतोऽस्यश्वेभ्यां त्वा सरस्वत्यै त्वं रायत्वा सूत्राम्ने एष ते योनिरश्वेभ्यां त्वा सरस्वत्यै त्वं रायत्वा सूत्राम्ने प्राणपामे अपानपाश्चक्षुष्पा श्रोत्रपाश्च मे वाचो मे विश्वभेषजो मनसोऽसि विलायकः अश्विना कृतस्य ते सरस्वती कृतस्य ग्रेण सूत्राम्ना कृतस्य उपाहोत उपाहोतस्य भक्षयामि समेद्ध इन्द्र उषसापने गभोर्जाबोर्भग्रद्भावृधानः त्रिभर्देवे स्पृगशता वज्रबाहुर्जघान वृत्रं विदुरो बवार नराशग्नसः प्रदिशो रोमिमानस्तनो न प्रते यज्ञस्य धामा गोभर्वपावान् मधो नासमञ्जन्यरण्यश्चन्द्रे यजते प्रजताः ईलितो देवैर्हरे वाम् अभिष्टराजुह्मान अवेशः शर्धमानः पुरन्दरो गोत्रभिद्वज्रबाहुरायात् यज्ञमुपनो जुषाणः जुषाणो बर्हिर्हरे वान्न इन्द्रः प्राचीनज्ञ सेदत्प्रदिशा पृथिव्याः पुरप्रथा प्रथमानज्ञस्य नमादित्ये रक्तं वसोभिः स्वजोषाः केन्द्रं दुरः कवश्यो धावमान
वृषाणयन्तु जनाय स्वपत्नेः द्वारो देवेरभितो विश्रायन्ताग् सुवेरा वीरं प्रथमानामहोभिः उषासा नक्ता बृहते बृहन्तं पयस्वते सुदुर्घेषो रमेन्द्रम् तं त्वं ततं पेषसा संवयन्ते देवानां देवं यजतस्वभुक्मे देव्यामिमानामनोषः पुरुत्राहोतार इन्द्रं प्रथमा सुवाचा मूर्धं यज्ञस्य मधुना दधाना प्राचीनं ज्योतिर्हविषा वृद्धातः तिस्रो देवैर्हविषा वर्धमाना इन्द्रञ्जुषाणा जनायो न पत्नेः अच्छन्नं दन्तं पयसा सरस्वतीर्लो देवी भारते विश्वतोर्तिः त्वष्टादधक्षुष्ममिन्द्राय वृष्णपाकोचष्टव्यशसे पुरोणे वृषाय जन्वृषाणां धोरेरेदामोर्धं यज्ञस्य समानत्वदेवान् वनस्पतिरवसृष्टो न पाशेस्मन्या समञ्जन्छमितान देवः इन्द्रस्य हव्यैर्जठरं प्रणानस्पदादियज्ञं मधुना घृतेन तोकानामिन्दं प्रति शोर इन्द्रो वृषायमान वृषभस्तो राषाढ घृतपृषा मनसा मोदमानः स्वाहा देवा अमृतामादयन्ताम् आयातिन्द्रो वास उपनयस्तुतः धमादस्तु सोषुरः मावृधानस्तवेशेत्यस्य पूर्वेर्द्योर्नक्षत्रमभिभूति पुष्यात् न इन्द्रो दूरधन असदभिष्टिकृतवसेयसदुग्रः ओज्येष्ठभर्नृपतिर्वज्रबाहुः सङ्गे समत्सोतुर्वणः पृतन्योन् न इन्द्रो हरिभर्यात् पच्छार्वाचेनावसे राधसे च तिष्ठाति वज्रे मघवाविरप्षेमै यज्ञमनो न वाजसातौ प्रातारमिन्द्रमवितारमिन्द्रज्ञ हवे हवे स्वहमग्नशो रमिन्द्रम् स्वयामि शक्रं बोरोतमिन्द्रज्ञ स्वस्ति नो मघवादात्पिन्द्रः इन्द्रसूत्रमा स्ववाम् अवोभिस्वमृळेको भवद विश्ववेदः बाधतां वेष अभयं गृणोत् स्ववीर्यस्य पतयस्यामाम् तस्य वयज्ञसो मतौ यज्ञयस्यापि भद्रे सो मनसे स्यामाम् ससूत्रमा स्ववाम् इन्द्रो अस्मै अरचिद्वेष स नुतुर्यो योतो आमन्द्रैरिन्द्रहरेभिर्याहि मयोररोमभिः मा त्वाके चिन्नया मन्मिन्न पाशिनोति धन्वे पतां एहे वेदिन्द्रं वृषाणं वज्रबाहुं वसिष्ठासो अभ्यक्षन्त्यर्कैः स नस्तुतो वीरवद्धातु गोमत्योऽयं पात स्वस्तिभिः सदा नः समेद्दो अग्निरश्विना तप्तो घर्मो विराट् सुतः
दुहेधेनुः सरस्वती सोमग्ने शुक्रमिहेन्द्रियम् तनोपाभिषजा सुतेष्विनो भा सरस्वती मध्वारजाग्रसेन्द्रियमिन्द्राय अधधर्महान् इन्द्रायेन्द्रुग्र सरस्वती नराशग्रसेन नग्नहुम् अधादामश्विना मधो भेषजं भिषजा सुते आजुक्वाना सरस्वतीन्द्रायेन्द्रियाणि वीर्यम् इळाभिरश्विना इषग्समोऽर्जग्सग् रयिन्दधुः अश्विना नमो च स्वतग् सोमग् शुक्रं परिस्वता सरस्वती तमा भारद्बर्हिषेन्द्राय आतवे कवश्यो नो यजस्वते रश्मिभ्यां दुरोदिशः इन्द्रो नरोदसी उभे दुहे कामान् सरस्वती उषासा नक्तमश्विना दिवेन्द्रज्ञ सायमिन्द्रियैः सञ्जानाने स्वपेशसा समञ्जाते सरस्वत्या पातन्नो अश्विना दिवा पाहिणक्तज्ञ सरस्वती देव्या होताराभिषजा पातमिन्द्रज्ञ सजा सुते तिस्रत्रेधा सरस्वत्यश्विना भारतीला तीव्रं परिस्वता सोम इन्द्राय सुषुपुर्मदम् अश्विना भेषजं मधो भेषजं नः सरस्वती इन्द्रे त्वष्टा यशश्रियज्ञरोपज्ञ रोपमधुस्तुते तथेन्द्रो वनस्पतिशशबानः परिश्रुतः केलालमश्विभ्यां मधु दुहेधेनुः सरस्वती गोभिर्न सोममश्विनामासरेण परिश्रुता समाधातज्ञ सरस्वत्या स्वाहेन्द्रे सुतं मधु अश्विना हविरिन्द्रियन्नमोचर्धिया सरस्वती आशुक्रमासुरात्वसो मघमिन्द्राय जभ्रिरे यमश्विना सरस्वती हविषेन्द्रमवर्धयन् सबिभेदबलं मघन्नमोजा आसुरे सजा तमिन्द्रं पशवस्व चाश्विनो भा सरस्वती दधाना अभ्यानोषत हविषा यज्ञ इन्द्रियैः य इन्द्र इन्द्रियं दधुः सवितावरुणो भगः ससुत्रामा हविष्पादर्यजमानाय सश्चतः सवितावरुणो दधत्यजमानाय दासुषे आदत्तनमोचर्वसो सुत्रामा बलमिन्द्रियम् परो नक्षत्रमिन्द्रियं भगेन सविता श्रियम् सुत्रामा यशसा बलं दधाना यज्ञमाशत अश्विना गोभिरिन्द्रियमश्वेभिर्वीर्यं बलम् हविषेन्द्रज्ञ सरस्वती यजमानमवर्धयन् ताना सत्या सुपेशसा हिरण्यवर्तने नरा सरस्वती हविष्मतेन्द्रकर्मासु नामतः ताभियजा सुकर्मणा सा सुदगा सरस्वती सवृत्रः शतक्रतुरिन्द्राय दधुरिन्द्रियम्
युवज्ञसुरामश्विना नमो च असुरेश च विपाणा सरस्वतेन्द्रं कर्म स्मावतात् पुत्रमेव पितरा अश्विनोभेन्द्रवधः काव्यैर्दग्नसनाभिः यत्स्वरामं व्यपेभश्च चेभिः सरस्वते त्वा मघवन्नभिष्णके यस्मिन्नश्वासर्षभास उक्षणो वशामेषा वसिष्ठा साहूताः केलालपे सोमा पृष्ठाय वेधसे हृदा मतिञ्जनयचारो मग्नये अहव्यज्ञहविरास्यते सृजे वघृतं चम्बे वसोमाः वाचसनिग्रयमस्मै शुवेरं प्रशस्तं धेहि यशसं बृहन्तम् अश्विना तेजसा चक्षुः प्राणेन सरस्वते वीर्यम् वाचेन्द्रबलेनेन्द्राय दधुरिन्द्रियम् गोमदूषुणा सत्याश्वापद्यातमश्विना भर्त्रे रुद्रा नृपाह्यम् न यत्परो नान्तरादधर्षद्गृषन्वसो दुःशग्रसोमर्त्यो रिपुः तान आमोह्लमश्विना स्वयं विषङ्गसन्दृशम् धृष्ण्याः वरिभोबिदम् पावकानः सरस्वते वाजभर्वाजिने पते यज्ञं धियावसः चोदयित्रे सोनृतानां चेदं देशमतीनां यज्ञं दध्ये सरस्वते महो अर्णः सरस्वते प्रचेदयति केतुना धियो विष्मा विराजते इन्द्राया हि चित्रभाणो सुताय मे त्वायवाः अन्वेभिस्तना भूतासाः इन्द्राया हि धियेषितो विप्रजोतस्वतावतः उपब्रह्माणि वाघताः इन्द्राया हि तो जान उपब्रह्माणि हरिवः सुते दधिष्वणश्चनाः अश्विना पिबता मधुसरस्वत्या सजोषसा इन्द्रः सुत्रामावृत्रः युषन्त अग्नसौम्यं मधु इमं ॐ त्रिगुंशत् विभज्य देवता अञ्जुहोति त्र्यावृतो वै देवाः त्र्यावृत इमे लोकाः येषान् लोकानामाप्यै येषान् लोकानां क्लृप्यै अपव एतस्मात् प्राणाः क्रामन्ति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सत्वं वै पूर्णाहुतिः सत्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति प्रजापतिरश्वमेधमसृजत तगं सृष्टन्न किञ्चनोदयच्छत् तं वै ईश्वदेवान्येवोदयच्छन् यद्वै ईश्वदेवानि जुहोति यज्ञस्योद्यत्यै स्वाहाधिमाधीताय स्वाहा स्वाहाधीतं मनसे स्वाहा स्वाहा मनः प्रजापतये स्वाहा काय स्वाहा कस्मै स्वाहा कतमस्मै स्वाहेति प्राजापत्ये मुख्ये भवतः प्रजापतिमुखाभिरेवैनं देवताभिरुद्यच्छते अदित्यै स्वाहादित्यै मह्यै स्वाहादित्यै सुमृडीकायै स्वाहेत्याह इयं वा अदितिः अस्या एवैनं प्रतिष्ठायोद्यच्छते
सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकायै स्वाहेत्याह वाग्वै सरस्वती वाचैवै नमुद्यच्छते पूष्णे स्वाहा पूष्णे प्रपथ्याय स्वाहा पूष्णे नरन्धिषाय स्वाहेत्याह पशवो वै पूषा पशुभिरेवै नमुद्यच्छते त्वष्ट्रे स्वाहा त्वष्ट्रे तुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहेत्याह त्वष्टा वै पशूनां मिथुनानागं रूपकृत् रूपमेव पशुषु दधाति अथो रूपैरेवै नमुद्यच्छते विष्णवे स्वाहा विष्णवे निखुर्यपाय स्वाहा विष्णवे निभूयपाय स्वाहेत्याह यज्ञो वै विष्णुः यज्ञायै वै नमुद्यच्छते पूर्णाहुतिमुत्तमाञ्जुहोति प्रत्युत्तब्ध्यै स यत्त्वाय सावित्रमष्टाकपालं प्रातर्निर्वपति अष्टाक्षरा गायत्री गायत्रं प्रातः सवनं प्रातः सवनादेवैनं गायत्र्याश्छन्दसोऽधिनिर्मिमीते अथो प्रातः सवनमेव तेन आप्नोति गायत्रीं छन्दः सवित्रे प्रसवित्र एकादशकपालं मध्यं दिने एकादशाक्षरा त्रिष्टुप् त्रैष्टुभं माध्यन्दिनगं सवनं माध्यन्दिना देवैनगं सवनात् त्रिष्टुभश्छन्दसोऽधिनिर्मिमीते अथो माध्यन्दिनमेव सवनं तेन आप्नोति त्रिष्टुभं छन्दः सवित्र असवित्रे द्वादशकपालमपराह्णे द्वादशाक्षरा जगति जागतं तृतीयसवनं तृतीयसवनादेवैनं जगत्याश्छन्दसोऽधिनिर्मिमीते अथो तृतीयसवनमेव तेन आप्नोति जगतीं छन्दः ईश्वरो वा अश्वः प्रमुक्तः परा अम्परावतङ्गन्तो ओह इह धृति स्वाहेह विधृति स्वाहेह रन्ति स्वाहेह रमति स्वाहेति चतस्र आहुतिर्जुहोति चतस्रो दिशः दिग्भिरेवैनं परिगृह्णाति आश्वत्थो व्रजो भवति प्रजापतिर्देवेभ्यो निलायत अश्वो रूपं कृत्वा सोऽश्वत्थे संवत्सरमतिष्ठत् तदश्वत्थस्याश्वत्थत्वं यदाश्वत्थो व्रजो भवति स एवैनं योनौ प्रतिष्ठापयति आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामित्याह ब्राह्मण एव ब्रह्मवर्चसं दधाति तस्मात् पुरा ब्राह्मणो ब्रह्मवर्चस्य जायत अस्मिन् राष्ट्रे राजन्य इषव्यः शूरो महारथो जायतामित्याह राजन्य एव शौर्यं महिमानं दधाति तस्मात् पुरा राजन्य इषव्यः शूरो महारथो जायत दोग्ध्रीधेनुरित्याह धेन्वामेव पयो दधाति तस्मात् पुरा दोग्ध्रीधेनुरजायत वोढानड्वानित्याह अनडुह्येव वीर्यं दधाति तस्मात् पुरा वोढानड्वानजायत आशुः सप्तिरित्याह अश्व एव जवं दधाति तस्मात् पुराशुरश्वो जायत पुरन्धिर्योषेत्याह योषित्येव रूपं दधाति तस्मात् स्त्रीयुवतिः प्रिया भावुका जिष्णुरथेष्ठा इत्याह आह वै तत्र जिष्णुरथेष्ठा जायते यत्रैतेन यज्ञेन यजन्ते सभेयो युवेत्याह यो वै पूर्ववयसि स सभेयो युवा तस्माद्युवा पुमान् प्रियो भावुकः आस्य यजमानस्य वीरो जायतामित्याह आह वै तत्र यजमानस्य वीरो जायते यत्रैतेन यज्ञेन यजन्ते निकामे निकामे नः पर्जन्यो वर्षत्वित्याह निकामे निकामे ह वै तत्र पर्जन्यो वर्षति यत्रैतेन यज्ञेन यजन्ते फलिन्यो न ओषधयः पच्यन्तामित्याह फलिन्यो ह वै तत्र औषधयः पच्यन्ते यत्रैतेन यज्ञेन यजन्ते योगक्षेमो नः कल्पतामित्याह कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते प्रजापतिर्देवेभ्यो यज्ञान् व्यादिशत् स आत्मन्नश्वमेधमधत्त तन्देवा अब्रुवन् एष वावयज्ञः यदश्वमेधः अप्येव नोऽत्रास्त्विति तेभ्य एतानन्न होमान् प्रायच्छत् तान जुहोत् तैर्वै स देवा न प्रीणात् यदन्न होमान् जुहोति देवानेव तैर्यजमानः प्रीणाति आज्येन जुहोति अग्नेर्वा एतद्रूपं यदाज्यं यदाज्येन जुहोति अग्निमेव तत्प्रीणाति मधुना जुहोति
महत्यैव एतद्देवतायै रूपं यन्मधुना जुहोति महतीमेव तद्देवतां प्रीणाति तण्डुलैर्जुहोति वसूनां वा एतद्रूपं यत्तण्डुलैर्जुहोति वसूनेव तत्प्रीणाति पृथुकैर्जुहोति रुद्राणां वा एतद्रूपं यत्पृथुकैर्जुहोति रुद्राणेव तत्प्रीणाति लाजैर्जुहोति आदित्यानां वा एतद्रूपं यल्लाजैर्जुहोति आदित्यानेव तत्प्रीणाति करम्बैर्जुहोति विश्वेषां वा एतद्देवानागं रूपं यत्करम्बैर्जुहोति विश्वानेव तद्देवान् प्रीणाति धानाभिर्जुहोति नक्षत्राणां वा एतद्रूपं यद्धानाभिर्जुहोति नक्षत्राण्येव तत्प्रीणाति सक्तुभिर्जुहोति प्रजापतेर्वा एतद्रूपं यत्सक्तुभिर्जुहोति प्रजापतिमेव तत्प्रीणाति मसूस्यैर्जुहोति सर्वासां वा एतद्देवतानागं रूपं यन्मसूस्यैर्जुहोति सर्वा एव तद्देवताः प्रीणाति प्रियङ्गुतण्डुलैर्जुहोति प्रियाङ्गाः वै नामैते एतैर्वै देवा अश्वस्याङ्गानि समदधुः यत्प्रियङ्गुतण्डुलैर्जुहोति अश्वस्यैवाङ्गानि सन्दधाति दशान्नानि जुहोति दशाक्षरा विराट् कृत्स्नस्यान्नाद्यस्यावरुध्यै प्रजापतिरश्वमेधमसृजत तगं सृष्टगं रक्षागस्य जिघागं सन् स एतान् प्रजापतिर्नक्तगं होमानपश्यत् तानजुहोत् तैर्वै स यज्ञाद्रक्षागस्य पाहन् यन्नक्तगं होमान् जुहोति यज्ञादेवतैर्यजमानो रक्षागस्य पहन्ति आज्येन जुहोति वज्रो वा आज्यं वज्रेणैव यज्ञाद्रक्षागस्य पहन्ति आज्यस्य प्रतिपदं करोति प्राणो वा आज्यं मुखत एवास्य प्राणं दधाति अन्नहोमान् जुहोति शरीरवदेवावरुन्धे व्यत्यासं जुहोति उभयस्यावरुध्यै नक्तं जुहोति रक्षसामपहत्यै आज्येनान्ततो जुहोति प्राणो वा आज्यं उभयत एवास्य प्राणं दधाति पुरस्ताच्चोपरिष्टाच्च एकस्मै स्वाहेत्याह अस्मिन्नेव लोके प्रतितिष्ठति द्वाभ्यागस्वाहेत्याह अमुष्मिन्नेव लोके प्रतितिष्ठति उभयोरेव लोकयोः प्रतितिष्ठति अस्मिग्गिश्चामुष्मिग्गिश्च शताय स्वाहेत्याह शतायुर्वै पुरुषः शतवीर्यः आयुरेव वीर्यमवरुन्धे सहस्राय स्वाहेत्याह आयुर्वै सहस्रम् आयुरेवावरुन्धे सर्वस्मै स्वाहेत्याह अपरिमितमेवावरुन्धे प्रजापतिं वा एष ईप्सतीत्याहुः यो अश्वमेधेन यजत इति अथो आहुः सर्वाणि भूतानीति एकस्मै स्वाहेत्याह प्रजापतिर्वा एकः तमेवाप्नोति एकस्मै स्वाहा द्वाभ्यागस्वाहेत्यभिपूर्वमाहुतिर्जुहोति अभिपूर्वमेव सुवर्गं लोकमेति एकोत्तरं जुहोति एकवदेव सुवर्गं लोकमेति सन्ततं जुहोति सुवर्गस्य लोकस्य सन्तत्यै शताय स्वाहेत्याह शतायुर्वै पुरुषः शतवीर्यः आयुरेव वीर्यमवरुन्धे सहस्राय स्वाहेत्याह आयुर्वै सहस्रम् आयुरेवावरुन्धे अयुताय स्वाहा नियुताय स्वाहा प्रयुताय स्वाहेत्याह त्रय इमे लोकाः इमानेव लोकानवरुन्धे अर्बुदाय स्वाहेत्याह वाग्वा अर्बुदं पाचमेवावरुन्धे न्यर्बुदाय स्वाहेत्याह यो वै वाचो भूमा तन्यर्बुदं पाच एव भूमा नमवरुन्धे समुद्राय स्वाहेत्याह समुद्रमेवाप्नोति मध्याय स्वाहेत्याह मध्यमेवाप्नोति अन्ताय स्वाहेत्याह अन्तमेवाप्नोति परार्धाय स्वाहेत्याह परार्धमेवाप्नोति
उषसे स्वाहा व्युष्ट्यै स्वाहेत्याह रात्रिर्वा उषाः अहर्व्युष्टिः अहोरात्रे एवावरुन्धे अथो अहोरात्रयोरेव प्रतितिष्ठति तायदुभयैर्दिवा वा नक्तं वा जुहुयात् अहोरात्रे मोहयेत् उषसे स्वाहा व्युष्ट्यै स्वाहोदेश्यते स्वाहोद्यते स्वाहेत्यनुदिते जुहोति उदिताय स्वाहा सुवर्गाय स्वाहा लोकाय स्वाहेत्युदिते जुहोति अहोरात्रयोरव्यतिमोहाय विभूर्मात्रा प्रभुः पित्रेत्यश्वनामानि जुहोति उभयोरेवैनं लोकयोर्नामधेयं गमयति आयनाय स्वाहा प्रायनाय स्वाहेत्युद्रावान् जुहोति ఓం నమో భగవత్యై దివ్య కళ్యాణ సుందర్యై నమో నమః. అదిగో చక్కని వేదమంత్ర విశేషాల చేత కీర్తించబడుతున్నటువంటి మాతృమూర్తి పద్మావతీదేవి చక్కగా భద్ర మంత్ర విశేషాలతో కైంకర్య పరుల ద్వారా క్షీరాభిషేక విశేషాన్ని స్వీకరించి చక్కని పవిత్రవంతమైనటువంటి హరిద్రాచూర్ణ అభిషేక విశేషాన్ని స్వీకరించారు. అమ్మా, సమస్తమైనటువంటి దేవతా నికరమంతా కూడా నిరంతరం కీర్తిస్తున్నటువంటి అద్భుతమైనటువంటి దివ్యమూర్తి పద్మావతి జయ విజయీభవ అంటూ అమ్మవారిని కీర్తిస్తూ ఉండగా అదిగో చక్కని స్వరూపంతో ప్రకాశిస్తున్నటువంటి మూర్తి మహాలక్ష్మీ నమస్తుభ్యం నమస్తుభ్యం సురేశ్వరి హరిప్రియే నమస్తుభ్యం నమస్తుభ్యం దయానిధే. అమ్మా మహాలక్ష్మి, సమస్తమైనటువంటి దేవతా నికరానికి నాయకురాలిగా కీర్తించబడుతూ అద్భుతమైనటువంటి మూర్తిమంతమైనటువంటి స్ఫురద్రూపంతో విజయాన్ని సుఖాన్ని సౌభాగ్యాన్ని చక్కగా అందిస్తున్నటువంటి భద్రలక్ష్మీమూర్తిగా నిరంతరం మా చేత కీర్తించబడుతున్నటువంటి మహాలక్ష్మి మీకు నమస్సుమాంజలులు. హరిప్రియురాల దయానిధే మీకు నమస్సుమాంజలులు అంటూ ఘంటానాదాల మధ్య చక్కగా భక్తులు కీర్తిస్తూ ఉండగా కైంకర్యపురులు అందిస్తున్నటువంటి సమస్తమైనటువంటి శక్త్యోపచార భక్త్యోపచార రాజోపచారాది ఉపచార విశేషాలను అమ్మవారు అందుకున్నారు. అదిగో చక్కని సాంబ్రాణి పరిమళాలను ఘంటానాదాల మధ్య అందుకుంటున్నటువంటి వారే అమ్మ ఘృత నీరాజన విశేషాన్ని చక్కగా అందుకున్నారు. స్వామి చిరునవ్వులతో సాక్షీభూతంగా సమస్తాన్ని కూడా ఆయన దర్శిస్తూ ఉండగా అదిగో నైవేద్యాన్ని చక్కగా అందించి తిరిగి ఆనంద ఘృత నీరాజన విశేషాన్ని అందించారు కైంకర్యపరులు. స్వామివారు చిరునవ్వులతో అమ్మవారికి అలంకరించిన అద్భుతమైన పరిమళ పుష్ప హారాన్ని తాము స్వీకరించి చక్కగా మాంగళ్య ధారణ చేస్తూ ఉన్నారు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. ఓం సంజ్ఞానం విజ్ఞానం ప్రజ్ఞానం జానదభిజానత్ సంకల్పమానం ప్రకల్పమానముపకల్పమానముపక్లుప్తం క్లుప్తం శ్రేయో వసీయ ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాతపగ్స్తపన్నభి తపన్ రోచనో రోచమానః శోభనః శోభమానః కళ్యాణః.
శోభానవాడు మనరే చెలులు నేడే పెళ్లి వేళ నేడే నాగవల్లి ఆడుచు శోభానవాడు మనరే చెలులు కనకాంబరుడతడు కనక కుచగిరికి కొనబుగలనిద్దరికి గూడె పొంతనము కనకాంబరుడతడు కనక కుచగిరికి కొనబుగలనిద్దరికి గూడె పొంతనము వనజనాభుడతడు వనజలోచనయికి ఘనమైన కంకణము కట్టరె చెరులు వనజనాభుడతడు వనజలోచనయికి ఘనమైన కంకణము కట్టరె చెలులు నేడే పెళ్లి వేళ నేడే నాగవల్లి ఆడుచు శోభానవాడు మనరే చెడులు ఓం అంభాగంసి జుహోతి అయం వై లోకోంభాగంసి తస్య వసవోధిపతయః అగ్నిర్జ్యోతిః యదంభాగంసి జుహోతి ఇమమేవ లోకమవరుంధే వసూనాగం సాయుజ్యం గచ్చతి అగ్నింజ్యోతిరవరుంధే నభాగంసి జుహోతి అంతరిక్షం వై నభాగంసి తస్య రుద్రా అధిపతయః వాయుర్జ్యోతిః యన్నభాగంసి జుహోతి అంతరిక్షమేవావరుంధే రుద్రానాగం సాయుజ్యం గచ్చతి వాయుంజ్యోతిరవరుంధే మహాగంసి జుహోతి असो वै लोको महागंसि तस्यादित्या अधिपतयः सूर्यो ज्योतिः यन्महागंसि जुहोति अमुमेव लोकमवरुन्धे आदित्यानागं सायुज्यं गच्छति सूर्यं ज्योतिरवरुन्धे नमो राज्ञे नमो वरुणायेति यव्यानि जुहोति अन्नाद्यस्यावरुध्यै मयो भूर्वातो अभिवातोऽस्रा इति गव्यानि जुहोति पशूनामवरुध्यै प्राणाय स्वाहा व्यानाय स्वाहेति सन्तति होमान् जुहोति सुवर्गस्य लोकस्य सन्तत्यै सिताय स्वाहेति प्रमुक्तिर्जुहोति सुवर्गस्य लोकस्य प्रमुक्त्यै
पृथिव्यै स्वाहान्तरिक्षाय स्वाहेत्याह यथा यजुरेवैतत् दत्वते स्वाहा दन्तकाय स्वाहेति शरीरहोमाञ्जुहोति पितृलोकमेव तैर्यजमानो वरुन्धे कस्त्वायुनक्ति सत्त्वायुनक्त्विति परिधीन कस्त्वायुनक्ति सत्त्वायुनक्त्विति परिधीन युनक्ति इमे वै लोकाः परिधयः इमानेवास्मै लोकान् युनक्ति सुवर्गस्य लोकस्य समष्ट्यै यः प्राणतो य आत्मदा इति महिमानौ जुहोति सुवर्गो वै लोको महः स्वर्गमेव ताभ्यां लोकं यजमानो वरुन्धे आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामिति समस्तानि ब्रह्मवर्चसानि जुहोति ब्रह्मवर्चसमेव तैर्यजमानो वरुन्धे यज्ञबीजमिति जुहोत्यनन्तरित्यै अग्नये समनमत्पृथिव्यै समनमदिति सन्नति होमाञ्जुहोति सुवर्गस्य लोकस्य सन्नत्यै भूताय स्वाहा भविष्यते स्वाहेति भूता भव्यौ होमौ जुहोति अयं वै लोको भूतम् असौ भविष्यत् अनयोरेव लोकयोः प्रतितिष्ठति सर्वस्याप्त्यै सर्वस्यावरुद्ध्यै यदक्रन्दः प्रथमं जायमान इत्यश्वस्तोमीयं जुहोति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेन आप्नोति सर्वं जयति यो अश्वमेधेन यजते य उचैनमेवं वेद यज्ञगं रक्षागस्य जिघागं सन् स एतान् प्रजापतिर्नक्तगं भौमान पश्यत् ता ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा గుణవంతురాలు కీగల మేల్ముంగా గుట్టుగల దానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు కీగల మేల్ముంగా గుట్టుగల దానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు కీగల మేల్ముంగా ఫలించును